नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकरं। शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। सर्वतन्त्रस्वतन्त्राय सदात्माद्वैतवेदिने श्रीमते शंकरार्याय वेदान्तगुरवे नमः। समेषां स्वागतम्। अद्यात्र वयं सर्वे अन्तर्जालमाध्यमेन समुपस्थिताः। उपस्थितिश्च इयम् अस्माकं वेदान्तोपदेशश्रवणनिमित्ता। तत्र अस्मदीयसंस्थानं रामकृष्णमिशन् विवेकानन्द शैक्षणिकशोधसंस्थानम् इति प्रसिद्धम्। अस्य संस्थानस्य संस्कृत एवं दर्शन इति विभागः। अनेन विभागेन प्रतिपर्यायं कार्यशालाः व्याख्यानमालाश्च आयोज्यन्ते। तत्र व्याख्यानमालान्तर्गतत्वेन अद्य आरभ्य ब्रह्मानन्दवल्ली तैत्तिरीयोपनिषदः ब्रह्मानन्दवल्लीम् आधारीकृत्य व्याख्यानकार्यक्रमः आयोजितः अस्ति। तस्मिन् कार्यक्रमे वयं सर्वेपि समुपस्थिताः। तत्र आदौ अहम् अस्य संस्थानस्य प्रतिकुलाधिपतिमहाराजाः श्रीमन्तः आत्मप्रियानन्दस्वामिनः, ते अस्य संस्थानस्य आधारभूताः। तेषाम् अनुग्रहं तेषाञ्च कृपां विना नैकोऽपि कार्यक्रमः साफल्यं प्राप्नुयात्। अतः प्रथमतः अस्य कार्यक्रमस्य आरम्भे तान् स्वामिनः अहं प्रणमामि। अन्ये च अस्य संस्थानस्य कुलाधिपतयः महाराजाः सर्वोत्तमानन्दस्वामिनः, तानपि प्रणमामि। परं संस्कृत एवं दर्शन विभागे विभागीयाः अध्यक्षाः महाराजाः जपसिद्धानन्दस्वामिनः, तानपि प्रणम्य सर्वान् अपि अत्र स्वागतं करोमि। परञ्च कार्यक्रमे अस्मिन् व्याख्यानमालान्तर्गतत्वेन ब्रह्मानन्दवल्लीमाधारीकृत्य व्याख्यानम् इदम् अद्य आयोज्यते इत्युक्तं। तत्र व्याख्यातृरूपेण समुपस्थिताः अस्माकम् आह्वानं सहर्षं स्वीकृत्य अत्र वर्तन्ते डॉक्टर श्रीमन्तः विश्वनाथ हेगडे महाभागाः। इमे महाभागाः अद्य प्रथमसत्रम् उद्घाटनसत्रम् अस्ति। इतः परं ब्रह्मानन्दवल्लीम् आधारीकृत्य व्याख्यास्यन्ति। ते अस्माकं सर्वेषामपि प्रसिद्धाः वर्तन्ते यद्यपि, तथापि अद्य कार्यक्रमेऽस्मिन् आदौ अहं यद्यपि प्रसिद्धतमाः इमे तथापि तेषां परिचयं कारयामि। यदस्माभिः पूर्वं ज्ञातमस्ति तत् स्मारयामि। इमे व्याख्यातृ रूपेण समागताः महाभागाः डॉक्टर विश्वनाथ हेगडे महाभागाः। इमे
तत्र पूर्वं राष्ट्रीय संस्कृत संस्थानम् इति प्रसिद्धमेकं संस्थानम् इदानीं केन्द्रीय संस्कृत विश्वविद्यालयः इति उच्यते। तस्य अंतर्गतत्वेन शृंगगिरौ राजीव गांधी परिसरः इति परिसरः वर्तते। तत्र असिस्टेंट प्रोफेसर इत्युक्तौ सहायकाचार्य रूपेण तत्र वेदांत विभागे इमे अध्यापयन्तः सन्ति। इमे च आचार्याः तत्रैव शृंगगिरौ स्वकीयं शास्त्राध्ययनं परिसमापितवन्तः। डॉक्टर प्रोफेसर गणेश ईश्वर भट्ट महाभागाः अस्माकं सर्वेषामपि प्रसिद्धाः इमे आचार्याः। अत्यन्तं शास्त्रेषु निपुणाः विद्वांसः। ते गणेश ईश्वर भट्ट महाभागाः एतेषाम् आचार्याणां व्याख्यातृ महोदयानां गुरवः भवन्ति। तेषाम् अधीने एतैः वेदान्तशास्त्रं तत्र अधीतमस्ति। MA इत्युक्तौ आचार्यकक्ष्या एतैः तत्र शृंगगिरौ परिसमापिता। परञ्च स्वकीयं विद्यावारिधिम् अर्थात् PhD अपि ते तत्रैव राष्ट्रीय संस्कृत संस्थानान्तर्गतत्वेनैव तत्र विद्यमाने परिसरे कृतवन्तः। तच्च परिसमाप्य अन्यान्य संस्थासु इमे पाठितवन्तः। तत्र एकलव्य परिसरः इति वर्तते राष्ट्रीय संस्कृत संस्थानस्यैव अर्थात् केन्द्रीय संस्कृत विश्वविद्यालयस्य अगरतलायां तत्र इमे अध्यापितवन्तः। इदानीम् अत्र राजन्ते शृंगेरी परिसरे एतेषाम् आचार्याणाम् अद्वैत शास्त्रे अध्यापनं प्रसिद्धमेव अस्ति। तत्र प्रायेण 10 वर्षेभ्यः इमे आचार्याः अध्यापयन्तः सन्ति, छात्रान् व्युत्पादयन्तः सन्ति। अत्रापि ब्रह्मानन्दवल्लीम् आधारीकृत्य इमे व्याख्यास्यन्ति, बहून् विषयान् तत्र छात्रान् बोधयिष्यन्ति इति वयं जानीमः एव। तत्र अन्यत् एतेषाम् आचार्याणां माहात्म्यं किं वक्तव्यम्। इमे आचार्याः वेदान्ते अन्येषु च शास्त्रेषु पारंगताः सन्त्येव। तावतैव न, अस्मिन् काले यदा वयं पुस्तकं स्प्रष्टुं किञ्च तत्र पुस्तकं पठितुमपि आलस्यम् अनुभवामः, तत्काले इमे आचार्याः तत्र विविधानि पुस्तकानि रचयन्ति, तेषाञ्च प्रकाशनं कारयन्तः सन्ति। तत्र एतेषां पुस्तकेषु अष्टव्याख्यानानां विमर्शनात्मकाध्ययन सहितः अर्जुन विषादयोगः श्लोकालोक टिप्पण्या संवलितश्च इति नामकं पुस्तकं, परं शारीरकमीमांसा शास्त्र संग्रहः इति, नदीस्तोत्राणि, तत्त्वसुरभि इत्यादीनि च अन्यानि पुस्तकानि न केवलं संस्कृते अपितु कन्नड इत्यादि अनेकासु भाषासु एतैः पुस्तकानि विरचितानि सन्ति, ग्रन्थाः विरचिताः, तेषाञ्च प्रकाशनं कृतमस्ति। तत् छात्राणां विद्यार्थिनां कृते अत्यन्तम् उपकाराय भवति। परम् एतेषां महाभागानां तत्र पुस्तक विरचनं, पुस्तक प्रकाशनं प्रसिद्धमेव इति कारणात् तत्र संस्कृत बुक अवार्ड इति कर्णाटक संस्कृत विश्वविद्यालयः इति वर्तते, तद्वारा एतादृश पुरस्कारः प्रदत्तः अस्ति। परञ्च अखिल भारतीय साहित्य परिषत् इति एका परिषद् वर्तते, अनया च परिषदा एतेषां कृते वाग्देवी पुरस्कारः प्रदत्तः अस्ति इति एवं रूपेण विविध पुरस्कारैः सम्मानिताः इमे आचार्याः। अद्य आरभ्य इतः परं कानिचन दिनानि अयं कार्यक्रमः अनुवर्तयिष्यते। तत्र व्याख्यातृरूपेण समागताः सन्ति, अतः तेषाम् अस्मत्पक्षतः, संस्थापक्षतः, छात्राणाम् अन्येषां च आचार्याणां पक्षतः अहं प्रणामान् विनिवेद्य स्वागतं व्याहरामि। स्वागतम् आचार्याः। परम् अन्ये च आचार्याः, अन्ये च छात्राः, श्रोतारः, अन्ये च विद्वांसः अत्र उपस्थिताः सन्ति। सर्वेषां कृते प्रणामान्, स्वकीयान् प्रणामान्, छात्राणां पक्षतश्च प्रणामान् विनिवेद्य सर्वेषां स्वागतं व्याहरामि।
इयं व्याख्या आचार्याणां या अत्र आयोजिता वर्तते तद्विषये किञ्चित् वदामि। ब्रह्मानन्दवल्लीम् आधारीकृत्य व्याख्यानम् इदं कुतः अस्माभिः कल्पितं, कुतश्च तद् उपकाराय भवति इति किञ्चित् चिन्तनीयं। तत्र उपनिषत्सु बहवः विषयाः अस्माभिः गूढं तत्त्वम् अस्माभिः तत्र अवलोकने सति ज्ञायते यत् बहुगूढं तत्त्वं तत्र प्रतिपादितमस्ति सर्वाष्वपि उपनिषत्सु। तत्र तैत्तिरीयोपनिषद्यपि आत्मतत्त्वप्रतिपादनम् अन्याश्च प्रक्रियाः आत्मतत्त्वप्रतिपादने अपेक्षिताः यद्यपि निरूपिताः, तथापि ब्रह्मानन्दवल्ली इति इयं वल्ली अत्यन्तं प्रमुखं स्थानं भजते। यदा वयम् आत्मज्ञानविषये चिन्तां कुर्मः तदा प्रथमतः आत्मस्वरूपादिविषयकः अस्माकं प्रश्नो जायते, जिज्ञासा भवति। तत्र अत्यन्तं तज्ज्ञाने सहकारीभूता भवति इयं वल्ली। अस्याश्च व्याख्यानम् अर्थात् भाष्यं श्रीमद्भिः भगवत्पादैः कृतं वर्तते। अत्यन्तं तत् रुचिकरं, पठने अत्यन्तं सुलभं प्रतीयमानं, गाढं तत्त्वं स्वान्तः प्रवेशयति इति ज्ञायते। तत्र सामान्यतः वेदान्तेषु प्रसिद्धिरस्ति यत् आत्मतत्त्वं प्रतिपादितमस्ति इति। आत्मतत्त्वप्रतिपादनम् इति केवलम् एकः विषयो न, आत्मतत्त्वप्रतिपादने अनेके विषयाः अस्माकम् अपेक्षिताः भवन्ति। तत्र अद्वैतम् इति उच्यते। अद्वैतप्रतिपादने ये अंशाः अपेक्षिताः तैत्तिरीयोपनिषदि प्रायेण सर्वेपि अंशाः ते प्रतिपादिताः सन्ति। तत्रापि ब्रह्मणः विषये प्रमुखतया पश्यामश्चेत् ब्रह्मानन्दवल्यां स्वरूपादिकं सर्वं विचारितं। तत्र च न केवलं तावत् ज्ञानस्वरूपम् आत्मनः उच्यते इति एतावतापि अलं न भवति, आनन्दस्वरूपत्वं यत् प्रतिपादितमस्ति। सामान्यजनानाम् आनन्दः एव आत्मा इत्युक्तौ सत्यां कश्चित् भ्रमः जायते, कथमेवं भवति इति। तच्च आनन्दमीमांसादिभिः अत्यन्तं स्पष्टतरं प्रतिपादितमस्ति। तत् वयं व्याख्याने सम्यक् ज्ञास्यामः। किञ्च न केवलं तावदैव, छात्राः ये पठन्तः सन्ति MA आचार्य इत्यादिषु, तेषामपि तेषां दृष्ट्यापि अयं कार्यक्रमः आचार्याणां यत् व्याख्यानं, विस्तृतं व्याख्यानं भविष्यति तत् अत्यन्तम् उपकाराय भविष्यति। यतोहि वेदान्तग्रन्थान् यदा वयं पठामः तदा ग्रन्थेषु तत्र तत्र श्रुतिवाक्यानि उदाहृत्य इदं तत्र उक्तम् इत्यादिकं प्रतिपादितं भवति। स्वरूपलक्षणविषये पश्यामश्चेत् ब्रह्मणः तदा सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिकम् उक्तं भवति। इदं सर्वं तत्र तत्र ग्रन्थेषु, प्रकरणग्रन्थेषु वा अन्येषु व्याख्यानग्रन्थेषु वा वयं पठित्वा गच्छामः, किन्तु तस्य किं तात्पर्यं, किं तत्र प्रतिपादितम् इति तथा ज्ञातं न भवति। अतः तत्सर्वम् अनेन व्याख्यानेन स्पष्टं भविष्यति इति वयं निश्चयेन जानीमः। परञ्च इदम् अन्यदपि अस्माकं सामान्यतः छान्दोग्योपनिषद् उपनिषद्वा बृहदारण्यकोपनिषद्वा यदा अस्माभिः पठ्यते तदा ज्ञायते उपनिषदि सर्वांशेनैव गूढं तत्त्वं प्रतिपादितं, तथापि छान्दोग्यस्य षष्ठः बृहदारण्यकस्य च तृतीयः अत्यन्तं ग्रन्थपठनेषु, व्याख्यानग्रन्थपठनेषु अग्रे वा किं भामत्यादिग्रन्थपठनेषु अत्यन्तम् उपकाराय भवति इति ज्ञायते। तद्वत् तैत्तिरीयोपनिषदः अपि ब्रह्मानन्दवल्ली इति इयं या वल्ली अस्ति सा वल्ली अत्यन्तम् उपकाराय भवति अस्माकं ज्ञानाय इति जानीमः। शिक्षावल्यादि च इतोपि अग्रे पाठः भविष्यति, अनुवर्तयिष्यते, तर्हि तदपि पाठयिष्यते समयः यदि लभ्येत। ब्रह्मानन्दवल्ली तु क्रमेण अत्र परिसमापयिष्यते एव इति एतावत् अहं भवतां कृते तत्र ज्ञापयामि। अन्यच्च
ये अत्र समुपस्थिताः आचार्याः श्रोतारः मुख्यातिथयः श्रीमन्तः विश्वनाथ हेगडे वर्याः अन्ये च छात्राः तथा ये अत्र संस्थाने विद्यमानाः श्रीमन्तः स्वामिनः अत्र अध्यक्षशराः प्रकृते विभागे विद्यमानाः जपसिद्धानन्द स्वामिनः विभागीयाः अध्यक्षाः प्रतिकुलाधिपतयः कुलाधिपतयः सर्वेषाम् अपि कृते मत्पक्षतः छात्राणां पक्षतश्च नमस्कारान् विनिवेद्य सर्वेषां स्वागतं व्याहृत्य स्ववाणीम् अत्रैव विरमामि। इदानीं आचार्याः प्रार्थ्यन्ते यत् स्वकीय वचोभिः छात्रान् किञ्चित् प्रचोदयन्तु। आचार्याः। ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांतिः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। या दुग्धापि न दुग्धेव कविदोग्ध्रिभिरन्वहं हृदि नः सन्निधत्तां सा सूक्तिधेनुः सरस्वती। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। अत्र समुपस्थिताः सर्वे विवेकानंद विश्वविद्यालयस्य स्वामिपादाः तत्रापि विशिष्य आत्मप्रियानन्दस्वामिनः एवमेव जपसिद्धानन्दस्वामिनः गौरववर्याः अन्ये च स्वामिपादाः एवमेव प्रतिभागिनः विद्वांसः। अद्यारभ्य तैत्तिरीयोपनिषदः ब्रह्मवल्लीम् अधिकृत्य विचारः प्रवर्तते इति महते मोदाय कल्पते। एतादृश अवसरं दत्तवद्भ्यः विवेकानंद विश्वविद्यालयस्य सर्वेभ्यः अहं प्रथमं प्रणामान् करोमि। तेभ्यः सर्वेभ्योऽपि प्रणामान् विधाय अद्यारभ्य यथा मद्गुरुणा उपदिष्टं यावच्च अहं जानामि तदनु अस्याः ब्रह्मानन्दवल्ल्याः शब्दशः विवेचनं कर्तुं प्रयते। तत्र अद्य आदिमदिनमिति कृत्वा किञ्चिदेव निरूप्य अग्रिमदिनेषु विस्तृततया वयं ब्रह्मानन्दवल्लीं पठिष्यामः। यदि संशयाः भवन्ति कक्षायाः समनन्तरं प्रष्टुं शक्यते अथवा मध्येपि कदाचित् प्रष्टुं शक्यम्। अत्र छात्राः वर्तन्ते इति कृत्वा छात्रान् उद्दिश्य अयं पाठः भविष्यति। तत्र प्रायः केचन पूर्वम् एतत् पठितवन्तः स्युः, केचन इदं प्रथमतया पठन्तः स्युः। अतः भिन्न अधिकारिणः अत्र वर्तन्ते इति कृत्वा तत्र सरलया भाषया यावच्छक्ति अहम् एतद् व्याख्यानं कर्तुम् इच्छामि। तत्र भवन्तः जानन्ति एव सर्वेपि प्रायः वेदान्तिनः इति कृत्वा, तथापि किञ्चित् तत्र पीठिकाम् उक्त्वा
अहम् अग्रे सरामि। वेदान्तः इति दर्शनं पूर्वोत्तरमीमांसादर्शनम् इत्यत्र अन्यतरदर्शनमिदं भवति। उत्तरमीमांसादर्शनम् अथवा वेदान्तः इति प्रसिद्धमस्ति। तत्र वेदस्य मुख्यतया चत्वारः विभागाः वर्तन्ते। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति। प्रत्येकं वेदे पुनः चत्वारो विभागाः। संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषदिति। प्रायः उपनिषद्भागः वेदस्य अन्ते भवति इति कृत्वा वेदान्तः इत्युक्ते वेदस्य अन्तिमो भागः इति रूढिः। वस्तुतस्तु वेदान्त इत्यत्र विद्यमान अन्तशब्दस्य निश्चयः इत्यर्थः। यथा सिद्धान्तः इत्युच्यते, राद्धान्तः, सिद्धान्तः, सिद्धः निश्चयः इत्यर्थः। तद्वदत्र वेदान्तः इत्यत्र विद्यमान अन्तशब्दस्य निश्चयः इत्यर्थः। तथा च अयं निश्चयात्मकः भागः कस्य? वेदस्य। वेदे यथा इदानीमेव गौरववर्यैः आचार्यैः इदानीमेव प्रतिपादितं, वेदे नानाविधविषयाः प्रतिपादिताः सन्ति। कर्म प्रतिपादितं वर्तते, उपासनं प्रतिपादितं वर्तते, एवमेव ज्ञानमपि प्रतिपादितमस्ति। तर्हि एतेषु वेदस्य तात्पर्यं कुत्र वर्तते इति निश्चयः अपेक्षितः भवति। किञ्च एतेषां सर्वेषामपि अधिकारिणः अपि भिन्नाः। तर्हि केन किं कर्तव्यम्, अपि च आत्यन्तिकं च किम् इति निश्चेतव्यं भवति। अतः इदमपि कर्तुं शक्यते, तदपि कर्तुं शक्यते इति यदि उच्यते तदानीं भ्रमः सञ्जायते। किं कर्म कर्तव्यम् अथवा उपासनम् अथवा ज्ञानम्, किञ्च एतेषां सर्वेषामपि फलं किं, तेषां स्वरूपं च किम् इति निश्चेतव्यं भवति। अत एव तृतीयाध्याये भगवद्गीतायाम् अर्जुनेन पृष्टम्, व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। अतः निश्चित्य वद, मया किं कर्तव्यमस्ति। यतः भवता कर्मापि उच्यते, अथवा कर्मभिन्नमपि किञ्चित् उच्यते, ज्ञानमपि श्रेष्ठमित्यपि उच्यते। तर्हि तत्र निश्चयः कः इति। अतः ततः परं वेदान्तस्य निश्चयः नाम वेदस्य समग्रस्य स्मृत्यादीनां सर्वेषामपि आधारभूतं यत् शास्त्रं, वस्तुतः शास्त्रपदवाच्यं यद् भवति, तस्य वेदस्य निश्चयः कुत्र, कस्मिन् अंशे निश्चयः इति निर्णेतुम् अयं भागः वर्तते। अत एव वेदान्तः इत्युक्ते उपनिषदः इत्यर्थः। तत्र उपनिषदः बह्व्यः वर्तन्ते। अष्टोत्तरशत उपनिषदः प्रसिद्धाः, ततोप्यधिक उपनिषदः वर्तन्ते, किन्तु सर्वाः उपनिषदः इदानीं नोपलभ्यन्ते इति कृत्वा अष्टोत्तरशत उपनिषदः। तत्रापि विशिष्य 10 उपनिषदाम् उपरि शाङ्करभाष्यं वर्तते। शङ्कराचार्यैः श्रीमद्भिः भगवत्पादैः भाष्यं लिखितमस्ति, तत्प्रसिद्धमस्ति। तत्र एकैकस्यापि वेदस्य नैकाः उपनिषदः वर्तन्ते। तत्र यजुर्वेदः इति, यजुर्वेदस्य पुनः विभागद्वयं, कृष्णयजुर्वेदः, शुक्लयजुर्वेदः इति। तत्रैव शाखाद्वयमपि वर्तते, तैत्तिरीयशाखा अनन्तरं वाजसनेयशाखा इति। तैत्तिरीयशाखायाम् इयम् उपनिषदायाति, तैत्तिरीयोपनिषत्। तत्र तैत्तिरीय आरण्यकस्य 7, 8, 9 प्रपाठके एताः उपनिषदः सन्ति, वल्यः सन्ति। अनन्तरं 10 प्रपाठकेन रूपेण महानारायणोपनिषत् श्रूयते। तथा च अत्र वल्लीत्रयं
नाम अस्याः उपनिषदः वल्लीत्वेन तत्र आख्यानमस्ति वल्लीत्वेन एषा उपनिषत् विभक्ता वर्तते तदेव अध्यायः इति कुत्रचित् उच्यते कुत्रचित् खण्डः इत्युच्यते कुत्रचित् ब्राह्मणम् इत्युच्यते उपनिषत्सु प्रथमब्राह्मणं द्वितीयब्राह्मणम् इत्येवं प्रथमखण्डः इति एवं तद्वदत्र कठोपनिषदपि कृष्णयजुर्वेदीया एव अस्ति तस्यामपि उपनिषदि वल्लीत्वेनैव अध्यायस्य नाम तत्र अध्यायः नाम उपाध्यायः वस्तुतः अध्यायद्वयं भवति एवम् अत्र तावत् वल्लीत्रयं शिक्षावल्ली ब्रह्मवल्ली भृगुवल्ली चेति एतासां तिसॄणां वल्लीनाम् उपरि एव शङ्कराचार्याणां भाष्यं वर्तते महानारायणोपनिषद् यद्यपि तैत्तरीय शाखान्तर्गता वर्तते तथापि तदुपरि भाष्यं न लिखितमिति कृत्वा वल्लीत्रयमेव अत्र परिगृह्यते तथा च शिक्षावल्ली इत्यस्याः अपरं नाम संहितोपनिषत् इत्यपि तथा च तत्र शिक्षावल्यां 12 अनुवाकाः सन्ति पुनः वल्ली अनुवाकत्वेन विभक्ता अस्ति एवमेव ब्रह्मवल्ली द्वितीयावल्ली आनन्दवल्ली इत्यपि तस्याः नाम आनन्दवल्ली इत्यपि कथ्यते ब्रह्मानन्दवल्ली इत्यपि कथ्यते ब्रह्मवल्ली इत्यपि कथ्यते तथा च एतत् सर्वं समानं ब्रह्मवल्ली ब्रह्मानन्दवल्ली अथवा आनन्दवल्ली इति ब्रह्मानन्दवल्यां 9 अनुवाकाः वर्तन्ते एवं भृगुवल्ली तत्र 10 अनुवाकाः सन्ति इत्थं 12 अनुवाकाः 9 अनुवाकाः 10 अनुवाकाः आहत्य 31 अनुवाकाः भवन्ति 31 अनुवाकाः सन्ति तत्र आदौ शिक्षावल्ली वर्तते तत्र शिक्षावल्यां तावत् शिक्षा इति तत्र शिक्षा इति छान्दसं दैर्घ्यं तथा च शिक्षावल्यां तत्र स्वरवर्णादि भेदः तत्र प्रतिपादितः अस्ति आहत्य तैत्तरीयोपनिषदः उपरि श्री सुरेश्वराचार्याणां वार्तिकं वर्तते सुरेश्वराचार्यैः श्रीमद्भगवत्पादैः तत्र भाष्यं लिखितम् अनन्तरं श्री सुरेश्वराचार्यैः वार्तिकं लिखितमस्ति तस्य वार्तिकस्य उपरि पुनः आनन्दगिरिटीका अस्ति अत्र तैत्तरीय मन्त्राणाम् उपरि शङ्कराचार्याणां भाष्यमस्ति तदुपरि पुनः आनन्दगिरिटीका वर्तते भाष्यस्य साक्षात् टीका आनन्दगिरिटीका इति पुनः एका टीका अस्ति वनमाला टीका इति तत्र अच्युतकृष्णानन्दतीर्थाः वनमाला टीकां ते रचितवन्तः पुनः वार्तिकस्य उपरि अपि आनन्दगिरि आचार्यैः टीका लिखिता अस्ति इत्येवं ग्रन्थपरम्परा वर्तते तैत्तरीयोपनिषदः अनन्तरं तैत्तरीयोपनिषत् तत्र पुनः शिक्षावल्यां वस्तुतः तत्र शिक्षा वारुणी याज्ञिकी इत्यपि विभागत्रयं क्रियते तैत्तरीयोपनिषदः विभागत्रयम् एवं नाम अपरप्रकारः अयं शिक्षा इत्युक्ते तत्र संहिता इत्युच्यते तस्य संहितोपनिषदिति नाम संहिता वारुणी याज्ञिकी इति संहिता इत्युक्ते तत्र प्रथम पाठकं भवति यत् शिक्षा इति तदेव संहितोपासनम् इत्यपि कथ्यते संहितोपासनं तत्र विहितमस्ति इति कृत्वा संहितोपनिषदिति एवमेव संहिता इत्यपि कथ्यते एवं द्वितीयं तावत् वारुणी विद्या इत्येव आयाति अत्र तथा च वारुणी इत्यत्र वरुणेन प्रवर्तिता इयं विद्या इति कृत्वा तत्र वारुणी इति कथ्यते तत्र वारुणी इत्यत्र अन्तर्गता भवति ब्रह्मवल्ली एवमेव भृगुवल्ली च तथा च संहिता इत्यत्र शिक्षा वारुणी इत्यत्र ब्रह्मवल्ली भृगुवल्ली च याज्ञिकी इत्युच्यते तद् अन्यत् अन्तिमं तत्र भाष्यं नास्ति महोपनिषत् नारायणोपनिषत् महानारायणोपनिषत् इति वा कथ्यते तत्र पूर्वतन शिक्षावल्ली प्रायः शिक्षावल्ली भवद्भिः पठिता इति चिन्त्यते ततः परमेव ब्रह्मानन्दवल्ली पठ्यते अतः शिक्षावल्यां तावत् वर्णस्वरादीनां विषये प्रथम आदौ उच्यते वर्णस्वरः मात्राबलं सामसन्तानः
इत्युक्तः शिक्षाध्यायः इति। तत्र वर्णोच्चारणार्थं विस्पष्टम् उच्चारणार्थम् एते सहकुर्वन्ति इति कृत्वा तेषां ज्ञानम् आदौ अपेक्षते। तथा च वर्णः, स्वरः, मात्रा, बलं, सामः, सन्तानः इति इतश्च प्रथमं निरूपितम्। अनन्तरं मेधाकामस्य तत्र जपार्थं मन्त्राः विहिताः। अनन्तरं श्रीकामस्य होमार्थं मन्त्राः विहिताः शिक्षावल्यां। क्रमेण विषयाः मया सङ्गृह्यन्ते। ततः परं व्याहृत्यात्मनः उपासनं स्वाराज्यफलार्थं विहितम्। ततः परं पाङ्क्तरूपेण हिरण्यगर्भोपासनमपि तत्र श्रुतम्। ततः परम् ओङ्कारोपासनं विहितम्। अनन्तरं ब्रह्मविद्याप्राप्तेः प्राक् कर्तव्यविशेषाः के इति तत्र उपदिष्टं गुरुमुखात्। इत्येवं मुख्याः विषयाः भवन्ति। आधिक्येन शिक्षावल्याम् उपासनम् उक्तमस्ति। यथा व्याहृत्यात्मनः उपासनं, हिरण्यगर्भोपासनं, अनन्तरं तत्र ओङ्कारोपासनम् इत्यादि। तथा च सगुणब्रह्मणः विषये तत्र शिक्षावल्यां प्रतिपादितम्। किन्तु एतत् ब्रह्मविद्यायाः प्राक् क्रियमाणं, नाम ब्रह्मविद्यार्थं, नाम यः ब्रह्म ज्ञातुमिच्छति अथवा ब्रह्म साक्षात् कर्तुमिच्छति तेन किं कर्तव्यम्, अथवा तस्य ज्ञानस्य स्वरूपं किं, कीदृशज्ञानं प्राप्तव्यं वर्तते, ब्रह्मणः किं स्वरूपं, मोक्षस्य किं स्वरूपं, तर्हि तादृशस्य मोक्षस्य साधनं किं भवति, तस्य लक्षणं किम् इत्यादि विचाराः इतः परम् अत्र आयान्ति ब्रह्मानन्दवल्याम्। एवमेव आनन्दस्यापि विचारः अत्र करिष्यते। अत्र प्रथमं ब्रह्मविद्यायाः उपस्थापनं क्रियते। ततः परं सृष्टिप्रक्रिया अपि निरूप्यते। पञ्चकोशाः अत्र निरूपिताः सन्ति। ततः परं प्रवेशश्रुतिविचारः अपि अत्र जिज्ञास्यते, मीमांस्यते। ततः परम् आनन्दमीमांसा इत्यस्ति। ततः परं तत्र उपसङ्क्रमणविचारः इत्येते विचाराः प्रामुख्येन अत्र अस्माभिः दृश्यन्ते। इत्येवं ब्रह्मवल्याः सारः। इतः परं साक्षात् वयम् उपनिषत् प्रविशामः। यथा पूर्वमेव उक्तं मया, तत्र 9 अनुवाकाः सन्ति इति। तत्र प्रथमः अनुवाकः आरभ्यते। आदौ तावत् शान्तिमन्त्रः कथ्यते। शान्तिमन्त्रस्य तत्र मङ्गलमेव प्रयोजनं, तस्य च निर्विघ्नता, विघ्नानां नाश एव प्रयोजनं भवति। तथा च प्रत्येकम् उपनिषदः एकैकः शान्तिमन्त्रः वर्तते। आदौ तावत् शिक्षावल्यां शन्नो मित्रः शं वरुणः इति मन्त्रः, शान्तिमन्त्रः तत्र उक्तः। अत्र तावत् शन्नो मित्रः शं वरुणः इति मन्त्रोऽपि शान्तिमन्त्र एव, तदपि अत्र अनुवर्तते। तेन साकं सहना भवतु इत्यपि अपरः शान्तिमन्त्रः अत्र पठ्यते। तथा च शान्तिमन्त्रद्वयं, शन्नो मित्रः शं वरुणः इति एकः शान्तिमन्त्रः, द्वितीयः शान्तिमन्त्रः तावत् सहना भवतु इति शान्तिमन्त्रः। अनन्तरम् आचार्यैः किञ्चित् मङ्गलम् अनुष्ठितमस्ति शिक्षावल्याः आरम्भे। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः इति। ततः परमुक्तं यैर्मे गुरुभिः पूर्वं पदवाक्यप्रमाणतः व्याख्याताः सर्ववेदान्ताः तान् नित्यं प्रणतोऽस्म्यहम् इत्येवं रूपेण तत्र एतत्त्रयं वयं पठितुं शक्नुमः कक्षायाः आरम्भे। इदानीं भाष्यम् आरभ्यते। प्रायः भवन्तः शान्तिमन्त्रं जानन्ति इति चिन्तये। पठामि मन्त्रं प्रथमं वारम्। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि
त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 इति एकः शान्तिमन्त्रः। ततः परम् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 इति द्वितीयः शान्तिमन्त्रः। तत्र पूर्वं तावत् शन्नो मित्रः शं वरुणः इत्यस्य शान्तिमन्त्रस्य अर्थः व्याख्यातः श्रीमद्भिः भगवत्पादाचार्यैः। अतः अत्र तस्य अर्थः न पुनः लिखितः, साक्षात् सहना भवतु इति मन्त्रस्य अर्थः व्याख्यायते। तथा च वयं भाष्यं प्रविशामः। शन्नो मित्रः इत्यादि अतीतविद्या प्राप्ति उपसर्गप्रशमनार्थः शान्तिः पठ्यते। तत्र प्रथमं किमर्थं शान्तिमन्त्रद्वयम् इति आचार्यैः प्रथमं निरूप्यते। शन्नो मित्रः इत्यादि अतीतविद्या प्राप्ति उपसर्गप्रशमनार्थः। अतीतविद्या नाम अत्र पूर्वम् उपासनानि उक्तानि, बहुविध उपासनानि उक्तानि। तदेव उपासनम् अत्र विद्याशब्देन कथ्यते। तथा च शिक्षावल्यां तत्र यानि उपासनानि उक्तानि तेषां तत्प्राप्ति उपसर्गप्रशमनार्थः। उपसर्गो नाम विघ्नाः। तथा च तादृशविघ्नानां निवारणार्थं शान्तिः पठिता, शान्तिमन्त्रः पठितः। इदानीं तु वक्ष्यमाणब्रह्मविद्या प्राप्ति उपसर्ग उपशमनार्थः शान्तिः पठ्यते शन्नो मित्रः सहना भवतु इति च। तथा च इदानीं तावत् तस्य प्रयोजनं भिन्नमस्ति। किम् इत्युक्ते विषयः भिन्नः अस्ति। वक्ष्यमाणब्रह्मविद्या प्राप्ति उपसर्ग उपशमनार्थः। इतः परं ब्रह्मविदाप्नोति परम् इति तत्र ब्रह्मविद्याधिकारः आरभ्यते। तथा च ब्रह्मविद्या प्राप्त्यर्थं ये उपसर्गाः वर्तन्ते, विघ्नाः वर्तन्ते, तेषाम् उपशमनार्थं शान्तिः पठ्यते। मन्त्रद्वयमत्र शान्तिमन्त्रद्वयम्। शन्नो मित्रः इति सहना भवतु इति च। तत्र शन्नो मित्रः इत्यादि पूर्ववत् स्पष्टम्। तत्र पूर्वमेव शिक्षावल्यां शन्नो मित्र इति शान्तिमन्त्रस्य अर्थः व्याख्यातः। अतः पूर्ववत् स्पष्टमस्ति, अर्थात् स एव अर्थः अस्यापि मन्त्रस्य। अत्र भेदो नास्ति इति कृत्वा पुनर्न व्याख्यास्यते। सहना भवतु इत्यत्र इदानीं तस्य मन्त्रस्य व्याख्यानम् आरभ्यते। सह नौ अवतु, सह नाववतु, एचो यवायावः नौ अवतु नाववतु इति भवति। सह नौ अवतु इति विच्छेदः। सह नौ अवतु, नौ सह अवतु। सह इत्युक्ते विसर्गः नास्ति, हकार एव। सह तेन सह इतिवत् अत्र नौ सह अवतु। नौ शिष्याचार्यौ इत्यर्थः। नौ नाम नौ शिष्याचार्यौ। तत्र अहम् आवां वयम् अस्मच्छब्दः, अस्मच्छब्दस्य नौ शिष्याचार्यौ अवतु। तत्र अहम् आवां वयं मां वा आवां नौ इति द्वितीया द्विवचनं। तत्र आवां नौ, नौ इत्युक्ते शिष्याचार्यौ इत्यर्थः। इदानीं शान्तिमन्त्रः केन पठ्यते? तत्र गुरुशिष्याभ्यां पठ्यते, किन्तु प्रार्थनारूपा वर्तते अयं शान्तिमन्त्रः। शान्तिमन्त्राः सर्वेपि प्रार्थनारूपाः भवन्ति। कुतः? यतः विघ्नध्वंसार्थं देवताः प्रार्थ्यन्ते। तत्र न केवलं विघ्नध्वंसः, अपि तु यः तत्र शिष्यः वर्तते तेन गुरुणा उपदिष्टं सर्वमपि विस्पष्टं ज्ञायेत। यदि तत्र संशयाः भवन्ति अथवा अग्रहः भवति, अर्थस्य ग्रहणं सम्यक् न भवति चेत् तदानीं विद्या न प्राप्यते। तथा च विद्या न प्राप्यते चेत् सम्यक्तया नावगम्यते चेत् निस्सन्दिग्धतया विप्रतिपत्त्यादि रहिततया अप्रतिपत्ति विप्रतिपत्तिरिति द्वयं सम्भवति कदाचित्। अप्रतिपत्तिर्नाम
ईषदपि नैव ज्ञायते विप्रतिपत्तिर्नाम तत्र संशयसहिततया ज्ञायन्ते तर्हि एतद्द्वयमपि न स्यात् अर्थात् विस्पष्टं ज्ञायेत इति कृत्वापि प्रार्थना क्रियते तथा च यथा गुरुणा उपदिश्यते वस्तुतः अत्र उपदेशः क्रियते उपदेशः श्रूयते च तर्हि उपदेशं यः करोति तस्यापि तथा स्पष्टार्थता स्यात् तस्यापि सम्भ्रमः न स्यात् सोऽपि समर्थः स्यात् तेन यज्ञायते तत् सम्यक् अवगमयितुम् शिष्यस्य मनसि तत् प्रविशेत् तथा तेन वक्तव्यं भवति तथा च तादृशसामर्थ्यं गुरोरपि स्यात् एवमेव तादृशसामर्थ्यं नाम श्रुत्वा सम्यक् अवधारणं कर्तव्यमस्ति शिष्येन छात्रेण अतः शिष्येनापि तादृशसामर्थ्यम् अवाप्तव्यं भवति तदर्थं प्रार्थना क्रियते सहनावतु इति मन्त्रे तदुभयमस्ति किन्तु इदानीं प्रार्थना केन क्रियते इति चेत् शिष्येण क्रियते गुरुस्तु आप्तकामः भवति गुरुः कृतार्थः वर्तते यः अधिकारिणे ब्रह्मज्ञानम् उपदिशति सः आचार्यः आचार्यस्तु कृतार्थः को गुरुः अधिगततत्त्वः शिष्यहिताय उद्यतः सततम् इति प्रश्नोत्तरमालिकायां भगवत्पादाचार्याः वदन्ति स एव गुरुः भवति यः तत्त्वज्ञानी अस्ति तेन तु प्राप्तव्यं सर्वं प्राप्तं वर्तते अतः इतः परं प्रार्थना न कर्तव्या वर्तते अतः शिष्येनैव उभयमपि प्रार्थ्यते मम गुरोः तादृशम् एतद् भवतु मम निर्विघ्नतया यथा सः मां बोधयेत् तथा आवयोः रक्षणं करोतु इत्यादि अतः शिष्येन एतत् प्रार्थ्यते सः नौ नाम नौ शिष्य आचार्यौ तथा च शिष्याचार्यौ सहैव अवतु रक्षतु इत्यर्थः आवयोः रक्षणं करोतु अनन्तरं सः नौ भुनक्तु अत्र सः नौ भुनक्तु भोजयतु भोजयतु इति वर्तते भोजयतु इति इत्युक्ते अर्थः भोजनं कारयतु इत्यर्थः भोजयतु इति किन्तु अत्र सः नौ भुनक्तु इत्यत्र आवयोः भोजनं कारयतु इत्यस्य कः आशयः भवति इति चेत् तत्र अप्रतिपत्ति विप्रतिपत्ति रहिततया यथा शब्दार्थ अवबोधः वाक्यार्थ अवबोधः स्यात् तथा अस्मान् अनुगृह्णातु इत्यर्थः तथा च सम्यक्तया प्रतिपत्तिः स्यात् उपदिष्टं सर्वं सम्यक् उपदेशोऽपि स्यात् उपदिष्टस्य सम्यक् अवगमनं धारणं च स्यात् बुद्धौ स्थिरीकरणं च स्यात् अत एव पूर्वमपि श्रुतं मे गोपाय इति एकः मन्त्रः आगतः शिक्षावल्यां यद्यत् श्रुतं तत्सर्वमपि गोपाय इति प्रार्थना कृता तद्वदत्रापि रक्षतु इति तथा च सहनौ भुनक्तु तथा च यथा सः अविस्मृत्य सर्वं वदेत् आलस्यादिरहिततया सः गुरुः मां बोधयेत् तद्वदनुगृह्णातु एवमेव मामपि सम्यक् यथा गुरुणा उपदिष्टं सर्वमपि विप्रतिपत्त्यादिरहिततया संशयादिरहिततया निस्सन्दिग्धतया मम यथा ज्ञानं स्यात् शब्दार्थसाक्षात्कारः स्यात् तथा करोतु भोजयतु अतः भोजयतु नाम अस्य सहनौ भुनक्तु शब्दार्थयोः अथवा शब्दस्य ये अर्थाः भवन्ति वाक्यस्य ये अर्थाः भवन्ति उपदिष्टस्य सम्यक्तया धारणं यथा स्यात् तथा अनुगृह्णातु इत्यर्थः अनन्तरं सह वीर्यं करवावहै तत्र भोजयतु इत्यत्र पालयतु इति अर्थः वाच्यार्थः भवति भोजयतु इत्यत्र पालयतु इति पालनं नाम एतदेव भवति नाम उक्तस्य सम्यक्तया ग्रहणं यदि भवति तदानीमेव तस्य पालनं रक्षणं च भवति उक्तस्य अर्थस्य श्रवणद्वारा वयं तस्य अर्थस्य प्रवेशः अस्माकं मनसि भवति तस्य मननेन पुनः रक्षणं भवति तत्र सन्दिग्धता या भवति अथवा सन्देहः या भवति तस्य निवारणमपि भवति तथा च तादृशरूपेण
पालयतु इति पालयतु नाम अस्माकं यत् ज्ञानं तत् पालयतु रक्षतु तथा सम्यक् ज्ञानं भवतु तस्य च पालनं करोतु इत्यर्थः अनन्तरं सह वीर्यं करवावहै सह वीर्यं विद्यादिनिमित्तं सामर्थ्यं करवावहै निर्वर्तयावहै अर्थात् विद्योदयः मम फलं वर्तते विवक्षितं फलम् अथवा मया प्राप्तव्यं फलं किमस्ति विद्योदयः विद्योदयो नाम साक्षात्कारः आत्मसाक्षात्कारः शिष्यः किमर्थं गुरुं तत्र उपसद्य प्रार्थयते किं प्रार्थयते ब्रह्मविद्यां प्रार्थयते किमर्थम् इति चेत् मोक्षार्थं तत् कदा सिद्ध्यति विद्योदये सति अविद्यानिवृत्तिपूर्वक परमानन्दप्राप्तिरेव मोक्षः तादृशमोक्षः ज्ञानेन प्राप्यते तथा च तादृशज्ञानं मम स्यात् अतः तादृशसामर्थ्यं मम स्यात् सह वीर्यं विद्यानिमित्तं सामर्थ्यं करवावहै नाम विद्योदयं प्रति निमित्ततया तत्र यदावयोः सामर्थ्यम् अपेक्षितम् ऊहापोहादिलक्षणम् इति व्याख्याने दत्तं तत्र गुरुणा उपदिष्टं गुरुणा यदा उच्यते तदानीमपि ऊहापोहादिसामर्थ्यं गुरोः भवेत् शिष्यस्यापि अवगमनसमये ऊहापोहादि सामर्थ्यम् अपेक्षितम् ऊहः अपोहः अर्थात् तर्कादीनां साधनत्वं वर्तते अत्र ब्रह्मज्ञाने किञ्चिदुच्यते चेत् तदेव अन्यत्र तस्य अन्वयः कर्तव्यः तेन तस्य शास्त्रज्ञानस्य विस्तारः सम्पादनीयः शिष्येण तथा अपोहः नाम निराकरणं तथा च एवं न स्यात् एवं न भवति इत्येवं रूपेण निराकरणम् एतादृशसामर्थ्यं युक्त्या अनुचिन्तं तस्य शिष्यस्यापि भवेत् अतः तदेव तस्य सामर्थ्यं भवति तादृशसामर्थ्यसहितावेव तत्र निर्वर्तयावहै करवावहै इत्यर्थः विद्यानिमित्तं यत् सामर्थ्यं वीर्यम् इत्युक्ते सामर्थ्यं बलं तादृशसामर्थ्यम् ऊहापोहादिसामर्थ्यं करवावहै निर्वर्तयावहै अनन्तरं तेजस्विनौ अधीतमस्तु तेजस्विनावधीतमस्तु तेजस्विनौ अधीतमस्तु तेजस्विनौ अधीतमस्तु इति द्वयमपि अस्ति तेजस्विनौ आवयोः तेजस्विनोः अधीतं स्वधीतमस्तु तेजस्विनौ अधीतमस्तु तेजस्विनोः अधीतं स्वधीतमस्तु अर्थात् यदस्माभिः अधीतं यद आवाभ्याम् अधीतं तत् सुअधीतमस्तु अर्थात् तस्य उत्कृष्टत्वं भवतु सौष्ठवं भवतु इत्यर्थः तस्याः तत्र विद्यायाः सौष्ठवं भवतु येन तत् साक्षात्कारं प्रति कारणं स्यात् तादृशं सौष्ठवं भवतु इत्यर्थः तेजस्विनौ अधीतमस्तु यदावाभ्याम् अधीयते तस्य सौष्ठवत्वं भवतु इत्यर्थः तेजस्विनौ आवयोः तेजस्विनोरधीतं स्वधीतमस्तु केवलम् अधीतं स्वधीतं कदा भवति इति चेत् तत् अर्थज्ञानस्य साक्षात्कारः यदि स्यात् यतः अनुभवात्मकविद्या इयम् अर्थात् अनुभवपर्यवसायी विद्या वर्तते बह्व्यः विद्याः भवन्ति ताः सर्वाः अपि विद्याः अपरोक्षज्ञानं जनयन्ति इति न इयं तु विद्या ज्ञानार्थं तच्च ज्ञानम् अनुभवपर्यवसायी अस्ति अतः अनुभवः नाम दृष्टफलं तादृशदृष्टफलं सिद्ध्येत् अदृष्टार्थं कर्माणि सर्वाण्यपि प्रायः अदृष्टफलकानि भवन्ति दृष्टफलकान्यपि भवन्ति किन्तु प्रायः वैदिकानि कर्माणि अदृष्टफलकानि भवन्ति विद्या तु इयम् अनुभवपर्यवसायी अस्ति यावत्पर्यन्तम् अनुभवः न भवति तावत्पर्यन्तं तत्र ज्ञानस्य सौष्ठवं नास्ति इत्येव अर्थः अतः ज्ञानं तदानीमेव अनुभवं जनयति यदा तत् सौष्ठवं प्राप्नोति सौष्ठवत्वं प्राप्नोति अथवा सुष्ठु भवति तत् सुष्ठु इत्यस्य भावः सौष्ठवं तथा च तथा समर्थं स्यात् इत्यर्थः नाम सन्देहादि दोषाः तत्र न स्युः यथा साक्षात्कार साधनं तत् स्यात् मम तथा सौष्ठवत्वं तस्य भवतु इति आशास्यते
तेजस्विनो आवयोः तेजस्विनोः अधीतं स्वधीतमस्तु अर्थज्ञानयोग्यमस्तु इत्यर्थः इति भाष्यकारे लिखितं तदेव अर्थज्ञानयोग्यमस्तु अर्थज्ञानयोग्यं तद्भवतु या विद्या अधीता सा अर्थज्ञानयोग्या भवतु अर्थज्ञानस्फुरणं भवेत् तत्र आदौ परोक्षज्ञानं जनयति अनन्तरं तस्यैव निदिध्यासनादिकं यदा क्रियते तदानीम् अपरोक्षात्मज्ञानं जनयति तथापि परोक्षं ज्ञानमपि तत्र आदौ निस्सन्दिग्धमेव स्यात् ततः परं तत् अनुभवपर्यवसायी एव वर्तते अतः केवलम् उपदेशः तस्य श्रवणमित्येतावता नालम् अपि तु तस्य साक्षात्कारः अपेक्षितः भवति अर्थज्ञानयोग्यम् अस्तु नाम कालेन तत् साक्षात्कारं जनयति चेदपि इदानीं सम्यक् श्रुते सत्येव सम्यक् तस्य अर्थस्य अवधारणं क्रियते चेदेव तत् कालेन तत् फलं जनयति दर्शनरूपफलं जनयति अतः आत्मावारे द्रष्टव्यः श्रोतव्यः इत्युक्तम् तथा च श्रुत्वा च मन्तव्यः अनन्तरं निदिध्यासितव्यः तेन दर्शनं भवति अतः यथा तत् दर्शनसाधनं स्यात् दर्शनं जनयेत् तथा तत् तादृशयोग्यं भवतु इत्यर्थः अर्थज्ञानयोग्यम् अस्तु अधीतं यदधीतं तद्योग्यं भवतु मा विद्विषावहै विद्याग्रहणनिमित्तं शिष्यस्य अथवा आचार्यस्य वा प्रमादकृतात् अन्यायात् विद्वेषः प्राप्तः तच्छमनाय इयम् आशीः मा विद्विषावः इति किमर्थम् एवम् उच्यते नाम आवयोः मध्ये कदापि विद्वेषः मा भूदिति आशास्यते मा विद्विषावहै परस्परम् आवयोः कदापि विद्वेषः न स्यात् कुतः द्वेषस्य सम्भवः कथं भवति शिष्याचार्ययोः विद्याग्रहणनिमित्तं तर्हि विद्याग्रहणनिमित्तं ग्रहणं नाम तत्र ज्ञानरूपग्रहणं भवतु स्वीकाररूपग्रहणं भवतु विद्यास्वीकारसमये अथवा विद्यायाः अवगमनसमये वा तादृशविद्याग्रहणनिमित्तं विद्याभ्यासः यदा क्रियते तत्समये शिष्यस्य आचार्यस्य वा प्रमादकृतात् प्रमादेन कदाचित् दोषः भवति नाम कदाचित् अन्यैः तत्र दुर्बोधः कदाचित् क्रियेत शिष्यस्य विषये गुरुं प्रति अथवा गुरोः विषये शिष्यं प्रति तादृशप्रमादवशात् कदाचित् तत्र गुरोः विषये शिष्यस्य प्रमादः स्यात् शिष्यस्य विषये गुरोः विद्वेषः स्यात् तादृशविद्वेषः शिष्येन परिहर्तव्यः यदि गुरौ मद्विषयकद्वेषः यदि सञ्जातः विद्याभ्याससमये तदानीं सः द्वेषः मया परिहर्तव्यः अथवा मयि एव यदि वर्तते तर्हि तादृशद्वेषः मया निराकर्तव्यः यतः गुरोः उपरि यदि श्रद्धा नास्ति गुरुवाक्ये यदि विश्वासः नास्ति तर्हि सा विद्या वस्तुतः फलं न जनयति सफलं न भवति अतः श्रद्धा आस्तिक्यबुद्धिः एवमेव गुरुवेदान्तवाक्येषु विश्वासश्रद्धा तर्हि गुरुवाक्ये विश्वासः स्यात् तर्हि तादृशश्रद्धायाः भञ्जकमिदं भवति द्वेषः भञ्जकः भवति अतः सः द्वेषः शिष्येण निवारणीयः तदर्थमेव सः प्रार्थनां कुरुते प्रमादवशात् शिष्यस्य वा आचार्यस्य वा प्रमादकृतात् अन्यायात् विद्वेषः प्राप्तः तच्छमनाय आशीः तादृशद्वेषः प्रसक्तः तदर्थं तस्य निवारणं भवतु तत्शमनाय आशीः प्रार्थना क्रियते मा विद्विषावहै इति मा विद्विषावः इति तथा च गुरौ अत्यन्तं श्रद्धा अपेक्षिता तदानीमेव विद्या सफला भवति यस्य देवे पराभक्तिः यथा देवे तथा गुरौ तस्यैते कथिता ह्यर्थाः प्रकाशन्ते महात्मनः अतः यथा देवे तत्र प्रकृष्टा भक्तिरपेक्षिता तद्वदेव गुरोः विषयेपि अत्यन्तं श्रद्धा अपेक्षिता तदानीमेव श्रद्धया अधीता विद्या एव सफला भवति अतः मा विद्विषावहै मैव इतरेतरं विद्वेषम् आपद्यावहै इतरेतरं इतरः इतरं परस्परमित्यर्थः मिथः परस्परं नाम छात्रः गुरुं वा गुरुः छात्रं वा न विद्वेषम् आपद्यावहै विद्वेषः न स्यात् आवयोः
ओम शांति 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 शांतिरिति त्रिर्वचनम् उक्तार्थम् त्रिर्वचनं नाम त्रिः कृत्वः त्रिवारम् इत्यर्थः त्रिवारं शांतिः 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 इति तत्र शान्तिमन्त्रेषु सर्वत्र उच्यते कुतः त्रिर्वचनम् उक्तार्थम् नाम पूर्वमेव शिक्षावल्याः यदा तत्र शन्नो मित्रः इति शान्तिमन्त्रस्य व्याख्यानं कृतं तत्सन्दर्भे एव त्रिवारं किमर्थं शान्तिरिति पठ्यते इति तस्य प्रयोजनमपि अभ्यधायि तत्र त्रिविध दुःखानि भवन्ति आध्यात्मिकम् आधिदैविकम् आधिभौतिकं चेति तत्र आध्यात्मिकं नाम शरीरे भवम् आध्यात्मिकं भवति आत्मनि भवम् आध्यात्मिकं दुःखं शरीरे पुनः द्विविध दुःखम् अनुभूयते शरीरे अनन्तरं मनसि च अतः आधि व्याधि इत्युच्यते आधिरूपं दुःखं व्याधिरूपं दुःखम् अनन्तरम् एतदेव आध्यात्मिकं दुःखम् आदिभौतिकं नाम भूतैः जायमानं दुःखं चोरादिभिः व्याघ्रादिभिः जायमानं दुःखं तत् आदिभौतिकम् इत्युच्यते आदिदैविकं दुःखं तत् दैवात् अदृष्टवशात् कर्मवशात् अथवा देवतानां शापवशात् जायमानं दुःखम् आदिदैविकम् इत्युच्यते इदं त्रिविधमपि दुःखं कदाचित् अस्माभिः प्रतिदिनं अथवा निरन्तरम् अनुभूयते एतेषां त्रिविधानां दुःखानां निवारणं भवतु येन विद्यामार्गे अग्रे गन्तुं शक्येत अतः निर्विघ्नतया गन्तुं शक्येत तदर्थं त्रिविध दुःखानां शान्त्यर्थं तत्र त्रिवारं शान्तिः शान्तिः शान्तिरिति पठ्यते वक्ष्यमाणविद्या विघ्नप्रशमनार्थं च इयं शान्तिः किमर्थम् अत्र शान्तिः इत्युच्यते वक्ष्यमाणविद्या विघ्नप्रशमनार्थं विद्यायाः विद्या अत्र उक्ता वर्तते विद्या नाम ज्ञानं ब्रह्मज्ञानमत्र प्रतिपाद्यते तत् प्राप्त्यर्थं तत्र ये विघ्नाः आधिक्येन भवन्ति अर्थात् ज्ञानमार्गे बहवः विघ्नाः भवन्ति विघ्नप्राचुर्यं वर्तते अत एव शृण्वन्तोऽपि बहवो यं न विद्युः आश्चर्यो वक्ता कुशलोऽस्य लब्धा आश्चर्यो ज्ञाता कुशलानुशिष्टः इति उपनिषद् वदति आत्मनः ज्ञानम् अत्यन्तं दुर्लभं तदर्थं तादृश दुर्लभे मार्गे अथवा तादृश अत्यन्तं कठिने मार्गे विघ्नाः आधिक्येन भवन्ति तथा च तत्र भगवद्गीतायामपि मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः एवमेव बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते तथा च आत्मविद्यायाः अथवा आत्मसाक्षात्कारस्य तथा दौर्लभ्यमुच्यते तदर्थं कुतः इति चेत् तत्र विघ्नाः अधिकाः भवन्ति तदर्थं तेषां विघ्नानां वक्ष्यमाण नाम अग्रे इदानीम् आरप्स्यमाण विद्या विघ्नप्रशमनार्थं विद्यायाः विघ्नाः ये भवन्ति तेषाम् उपशमार्थं च इयं शान्तिरुच्यते अविघ्नेन आत्मविद्याप्राप्तिः आशास्यते तन्मूलं हि परं श्रेयः इति तत्र अविघ्नेन आत्मविद्या प्राप्तिः आशास्यते तत्र आशा नाम प्रतीक्षा अथवा प्रार्थना क्रियते किमिति अविघ्नेन आत्मविद्या प्राप्तिः विघ्नरहिततया विघ्ननाशनपुरस्सरं तत्र आत्मविद्यायाः प्राप्तिर्भवतु अतः विघ्नाः न सन्ति न भवन्ति चेत् अत्यन्तं शीघ्रतया तत् फलदायी भवति अतः यतः प्रतिबन्धकाभावः अपि कार्यसामान्यं प्रति कारणम् इत्युच्यते यथा कालः अदृष्टम् इत्यादीनि कारणानि भवन्ति तद्वत् प्रतिबन्धकाभावः अपि कार्यसामान्यं प्रति कारणं भवति तर्हि श्रुतस्य उपदेशस्य साफल्यं तदानीमेव प्राप्यते यदि तत्र प्रतिबन्धकानि न भवन्ति अतः प्रतिबन्धकस्य क्षयः भवतु तद्वारा अविघ्नेन आत्मविद्याप्राप्तिः भवतु इति अत्र प्रार्थना कृता कुतः तन्मूलं हि परं श्रेयः अर्थात् विद्यया एव ज्ञानेनैव तत्र आत्मसाक्षात्कारः भवितुमर्हति तत्र इदानीमपि आत्मा वर्तते सर्वेपि वस्तुतः आत्मनः अनुभवं प्राप्नुवन्ति तथापि आत्मनः स्वरूपम् इदानीं वर्तते चेदपि तदाच्छादितमस्ति किं तत् इत्युक्ते अज्ञानम् इत्युच्यते तादृश अज्ञानं प्रतिबन्धकं वर्तते अतः माया अथवा अज्ञानं तस्य नाशनेन तस्य नाशार्थं ज्ञानमेव साधनं भवति न तु कर्म
न तु उपासनं साक्षात्। अतः साक्षात् साधनं ज्ञानमेव इति कृत्वा आत्मविद्यया एव मोक्षः प्राप्यते, मोक्षं प्रति आत्मज्ञानस्य साधनत्वम्। अतः तादृशमोक्षसाधनीभूतम् आत्मज्ञानं मम क्षिप्रं भवतु। क्षिप्रं कदा भवति इति चेत् यदि विघ्नाः नश्यन्ति, प्रतिबन्धकानि नश्यन्ति। अतः प्रतिबन्धकानां नाशो भवतु। तद्वारा तन्मूलं हि परं श्रेयः। परं श्रेयः श्रेयश्च प्रेयश्च मनुष्यमेतः तौ सम्परीत्य विविनक्तिधीर इति कठोपनिषदि उक्तम्। तथा च श्रेयः अत्र परं श्रेयः इत्यनेन मोक्षरूप तत्र चरमपुरुषार्थः अत्र प्रतिपाद्यते। तादृश परमपुरुषार्थस्य प्राप्त्यर्थम् अविघ्नता भवतु, तादृश अविघ्नतायाः सम्पादनं भवतु इति तत्र प्रार्थनं क्रियते। इत्येवं सहना भवतु इति शान्तिमन्त्रः। एतेन अत्र अद्यतनकक्षां समापयामः। यदि संशयाः सन्ति चेत् प्रष्टुं शक्नुवन्ति, अन्यथा कक्षामत्रैव स्थापयामः। संशयाः सन्ति वा? ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते